हरिः ॐ शम्भवाय मयो भवाय मयो भवाय शम्भवाय शम्भवाय मयो भवाय शम्भवायेति शम्भवाय मयो भवाय शङ्कराय शङ्कराय मयो भवाय मयो भवाय शङ्कराय मयो भवायेति मयः भवाय शङ्कराय मयस्कराय मयः कराय शङ्कराय शङ्कराय मयस्कराय शङ्करायेति सम्मकराय मयस्कराय शिवाय शिवाय मयः कराय मयस्कराय शिवाय मयः करायेति मयः कराय शिवाय शिवतराय शिवतराय शिवाय शिवाय शिवतराय शिवतराय